प्रसन्नवदनां सौभाग्यदां भाग्यदाम् अस्याभ्याम् अभयप्रदां मणिगणिः नानाविधैर्भूषितं भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिविश्वेशितां वासे पङ्कजसुक्तां सदा शक्तिः सरसिजनिधये सरोजहस्ते धवलकान्दमालशोभे भगवते हरिवल्लभे मनोगे त्रिभुवनभूषितकरि प्रसीदमध्यम् ॐ प्रकृतिं विकृतिं विद्यां विश्वरूपसुलप्रदां श्रद्धां मूर्तिं वासं पद्मालयां पद्मां श्रुतिं सोहां सुधां सुधां धन्यां हिरण्मयी लक्ष्मी नित्यपुष्पा विभावरी अदितिं च विधिं विद्यां वसुधां वसुधारिणीं नमामि कमलाकान्तां कामाक्षीं क्रोधसम्भवाम्